ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणे समासस्वरप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य समासस्वरप्रकरणस्य अस्माकं क्रमे चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र सर्वादौ द्विगौ प्रमाणे इति सूत्रस्य प्रत्युदाहरणविचारः कृतः। द्विगौ किं व्रीहिप्रस्थः, अत्र द्विगुसमासः नास्ति, अतः उक्तेन सूत्रेण पूर्वपदप्रकृतिस्वरः न भवति। प्रमाणे किं परमसप्तसमम् अत्र नाम प्रमाणार्थता न गम्यमाना भवति तत्पुरुषसमासस्य इति कृत्वा पूर्वपदप्रकृतिस्वरः न भवति। तदनन्तरं गन्तव्यपण्यं वाणिजे इति अग्रिमं सूत्रं पठितं। वाणिज्यशब्दे परे तत्पुरुषे गन्तव्यवाचि पण्यवाचि च पूर्वपदं प्रकृतिस्वरम् इति अर्थः दृष्टः। मद्रवाणिजः गोवाणिजः, अत्र सप्तमी समासः भवति इत्युक्तं। मद्रशब्दः रक् प्रत्ययान्तः। ततः प्रत्युदाहरणं दृष्टं। गन्तव्येति किं परमवाणिजः इति। ततः मात्रोपज्ञोपक्रमच्छाये नपुंसके इति अग्रिमं सूत्रं पठितं। मात्रादिषु परतः नपुंसकवाचिनि तत्पुरुषे तथा नाम पूर्वपदप्रकृतिस्वरत्वं भवति इति। भिक्षायास्तुल्यप्रमाणं भिक्षामात्रं। भिक्षाशब्दो गुरोश्च हलः इत्यप्रत्ययान्तः। पाणिन्युपद्यं, पाणिनिशब्दः आद्युदात्तः। नन्दोपक्रमं, नन्दशब्दः पचाद्यजन्तः। इषु इच्छायां इषुच्छायम्, इषु शब्दः आद्युदात्तः नित्वात्। नपुंसके किं कुड्यच्छाया। इमानि उदाहरणानि प्रत्युदाहरणानि च अस्मिन् सूत्रे चर्चितानि। ततः अग्रे सूत्रं पठितं। सुखप्रिययोर्हिते इति। एतयोः परयोः हितवाचिनि तत्पुरुषे तथा नाम पूर्वपदप्रकृतिस्वरः भवति। गमनप्रियं, गमनसुखम् इति पठितं। गमनशब्दे लित्स्वरः भवति इत्युक्तं। हिते किं परमसुखम्, अत्र हितविवक्षा नास्ति इति कृत्वा पूर्वपदप्रकृतिस्वरत्वमपि न भवति। ततः प्रीतौ च इति अग्रिमं सूत्रं पठितं। प्रीतौ गम्यमानायां प्रागुक्तं ब्राह्मणसुखं पायसं छात्रप्रियो नध्यायः। ब्राह्मणच्छात्रशब्दौ प्रत्ययस्वरेण अन्तोदात्तौ इत्युक्तं। प्रीतौ किं राजसुखं। सम्यक्। तदनन्तरं सूत्रं पठितं। स्वं स्वामिनि इति। स्वामिशब्दे परे स्ववाचि पूर्वपदं तथा। गोस्वामी, स्वं किं परमस्वामी। ततः अग्रिमं सूत्रं पठितं। पत्या वैश्वर्ये, ऐश्वर्यवाचिनि, ऐश्वर्यार्थे पतिशब्दे परे पूर्वपदं प्रकृतिस्वरं भवति तत्पुरुषे इति अर्थः दृष्टः। दमूना गृहपतिर्दमे, गृहपतिः इति सूत्रं पठितं। ततः न भूवाक्चिद्दिधिषु इति अग्रिमं च सूत्रं पठितं। पतिशब्दे ऐश्वर्यवाचिनि तत्पुरुषे नैतानि प्रकृत्या, नाम निषेधः अत्र आरब्धः। भुवः पतिर्भूपतिः, वाक्पतिः, चित्पतिः, दिधिषु पतिः इति इमानि च उदाहरणानि तत्र दृष्टानि। तदनन्तरं
अग्रिमं सूत्रं पठितं वा भुवनम् इति। तत्र उक्तविषये इत्युक्तं, नाम तत्र ऐश्वर्यवाचिनि प्रतिशब्दे परे भुवनशब्दः यः तस्य पूर्वपदप्रकृतिः विकल्पेन भवति इति। भुवनपतिः इति उदाहरणं दृष्टं। ततः भूसु धूभ्रश्चिभ्यः इति क्युन्नन्तः भुवनशब्दः, नाम तस्मात् तत् क्युन्नन्तः इति कृत्वा आद्युदात्तता भवति नित्यादिर्नित्यमित्यनेन इति भावः। ततः आशङ्काबाधने दीयस्सु सम्भावने इति अग्रिमं सूत्रम् अस्माभिः आरब्धम्। अस्य सूत्रस्य पदच्छेदः विग्रहः च पठितः। तत्र सूत्रार्थः अपि पठितः। आशङ्कबाधनेदीयस्सु उत्तरपदेषु सम्भावनवाचिनि तत्पुरुषे पूर्वपदं प्रकृतिस्वरं स्यात् इति व्याख्यायां सूत्रार्थः यः उक्तः सः अपि अस्माभिः पठितः। अस्य सूत्रस्य उदाहरणानि तु अस्माभिः द्रष्टव्यानि वर्तन्ते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। वा भुवनम् उक्तविषये इति ऐश्वर्यवाचिनि परिशब्दे परे भुवनशब्दः पूर्वपदप्रकृतिस्वरः स्यात्। पत्या वैश्वर्ये इति प्राप्ते विकल्पोऽयम्। भुवनपतिरिति भुवनशब्दः क्युन् प्रत्ययान्तो नित्स्वरेणाद्युदात्तः। आशङ्कबाधनेदीयस्सु उत्तरपदेषु आबाधे इति वक्तव्यं वा इति। अस्तु। सम्भावनवाचिनि तत्पुरुषे पूर्वपदं प्रकृतिस्वरं स्यात्। शकिशङ्कायां बाध्रिलोडने आङ् पूर्वाभ्यां कर्मणि घञ् अतिशयेन अन्तिकन्नेदीयः द्वयोः अन्तिकयोर्मध्ये एकस्य अतिशयविवक्षायाम् ईयसुनि अन्तिकबाढयोः इति नेदादेशः। गमनाशङ्कादयो विशेषणसमासाः मयूरव्यंजकादयो वा इति। गमनाशङ्कादयो विशेषणसमासः, नाम विशेषणसमासाः अत्र आश्रीयन्ते। क्व तत्र गमनाशङ्कमस्ति, गमनबाधम् अस्ति इति एतादृशेषु प्रयोगेषु तत्र विशेषणसमासाः अथवा मयूरव्यंजकादित्वात् समासनिर्वाहः कर्तव्यः इति व्याख्यात्र उक्तम्। इति एतावत्पर्यन्तः व्याख्याभागः च गते पाठे पठितः। अयं चतुर्थः पाठः समासप्रकरणस्यास्य क्षन्तव्यः समासस्वरप्रकरणस्यास्य अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् अस्य प्रकरणस्य तत्र अग्रिमः पञ्चमः पाठः अस्माकं क्रमे आरब्धः भवति। इदानीं प्रकृतसूत्रे सम्भावने इत्युक्तं खलु, तद्विषये उच्यमानं वर्तते। व्याख्याता इङ्गितं करोति अस्तित्वाध्यवसाय इति। अस्तित्वनिश्चयः, तत्र मूले उक्तं खलु अस्तित्वाध्यवसायः सम्भावनं, नाम सम्भावनं प्रकृते अस्तित्वाध्यवसायः इति भवति। तत्र अस्तित्वनिश्चयः इति, अध्यवसायो नाम निश्चयः, सम्यक् अस्तित्वस्य निश्चयः इति। उदाहरणं पश्यामः। गमनाशङ्कमिति, एवं खलु। तत्र व्याख्याता कथयति पूर्वपदानि लुडन्तानि, न गमनाशङ्कं, गमनबाधं,
गमननेदीयः। तत्र मूले यानि उदाहरणानि उक्तानि तत्र पूर्वपदं सर्वत्र गमन इत्येव दृश्यमानं वर्तते। अतः इमानि नाम सर्वत्रापि गमनशब्दः यः वर्तते सः ल्युडन्तः ल्युडन्तः अस्ति इति कृत्वा लिति इत्यनेन सूत्रेण तत्र आद्युदात्तता भवति सर्वत्रापि। तर्हि तदेव प्रकृते समासप्रकारः अपि उक्तः एव, नाम विशेषणसमासो वा मयूरव्यंसकादित्वाद् वा प्रकृते समासनिर्वाहः कर्तव्यः, एवं खलु। अपि च सम्भावनं प्रकृते गम्यमानं भवति तत्पुरुषस्य अस्तित्वाध्यवसायः, नाम अस्तित्वस्य निश्चयः। तत्र लित्स्वरः व्याख्याता कथयति पूर्वपदानि ल्युडन्तानि तत्र लित्स्वरः गमनम् आशङ्क्यते इत्यादि। अस्तु, तस्य अर्थः मूले उक्ताः खलु। मूले पश्यन्तु, गमनाशङ्कं गमनाबाधं गमनाशङ्कम् इत्यत्र गमन आशङ्क इत्यनयोः समासः जातः वर्तते। गमनाबाधमित्यत्र गमन आबाध इत्यनयोः समासः जातः वर्तते। गमननेदीयः इत्यत्र गमननेदीयस् इत्यनयोः समासः जातः वर्तते। एतदुदाहरणत्रयस्यापि तत्र क्रमशः अर्थं कथयन्नस्ति मूले, एवं खलु। किं कथयति नाम गमनम् आशङ्क्यते आबाध्यते निकटतरं वा सम्भाव्यते इति। अस्तित्वस्य अध्यवसायः नाम कस्यचित् अस्तित्वस्य सत्तायाः अध्यवसायः निश्चयः तद् अत्र सम्भावना पदेन ग्राह्यम्, एवं खलु। गमनम् आशङ्क्यते, गमनम् आबाध्यते, गमनं निकटतरं वर्तते। व्याख्याता इतोपि स्पष्टं करोति, पश्यन्तु। सम्भाव्यते इति प्रत्येकमन्वयः, एवं खलु। गमनम् आशङ्क्यते इति सम्भाव्यते, गमनम् आबाध्यते इति सम्भाव्यते, गमनं निकटतरम् अस्ति वा इति सम्भाव्यते इति अस्ति इति अर्थः अत्र अवगन्तव्यः। समीचीनम्। अग्रे किं कथयति मूले सम्भावने किं परमनेदीयः एकं प्रत्युदाहरणं प्रदत्तं चेदपि पर्याप्तं भवति। परमनेदीयः प्रकृते सम्भावना गम्यमाना न भवति। कुतः? यतः तत्र उदाहरणस्य विवक्षा तथा नास्ति। नाम परमं निकटतरं वर्तते किञ्चन, तत्र सम्भावना वा आशङ्का वा क्षन्तव्य, तत्र सम्भावना विवक्षा नास्ति, सः अस्ति एव निकटतरः इति कृत्वा प्रकृते पूर्वपदप्रकृतिस्वरत्वं न भवति। मुख्यं कार्यं तदेव खलु। सर्वत्रापि लित्वात् गकारोत्तरवर्ती यः अकारः वर्तते उदाहरणेषु सः लित्वात् उदात्तः भवति। ततः समासस्य इत्यनेन समस्तपदस्य अन्तोदात्तता प्राप्ता। तां प्रबाध्य प्रकृते पूर्वपदप्रकृतिस्वरः भवति। तं पूर्वपदप्रकृतिस्वरमाश्रित्य शेषनिघातः भवति। शेषनिघातबलात् ततः उदात्तादनुदात्तस्य स्वरितः इति स्वरितात् संहितायानाम् अनुदात्तानाम् इति एकश्रुतिः च तत्र अवगन्तव्या भवति इति एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रं पठामः। तत्र मूले व्याख्यायाञ्च सूत्रं दृश्यते, पूर्वे भूतपूर्वे इति। सम्यक् क्षन्तव्यः। पूर्वे इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। भूतपूर्वे इत्यपि सप्तमी विभक्तेः एकवचनान्तं पदं भवति। पूर्वं भूतः भूतपूर्वः, तस्मिन् भूतपूर्वे समासप्रकरणे आरम्भे अस्माभिः इदमेव रूपं साध्यते इति भवन्तः जानन्ति।
प्रकृते अपि तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीया कृत्याः इति अस्मात् सूत्रात् तत्पुरुषे इति अनुवर्तते। सम्यक्। ततः बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदमिति च अनुवर्तते। समीचीनं। मूले सामान्यत्वात् सूत्रार्थः नोक्तः, व्याख्याता सूत्रार्थं कथयन्नस्ति तत् पश्यामः। कथयति भूतपूर्वार्थे पूर्वशब्दे परे, नाम भूतपूर्वार्थे यः पूर्वशब्दः भवति सः यदा परतः भवति पूर्वपदं प्रकृतिस्वरं स्यात्। पूर्वपदं यद् वर्तते तस्य प्रकृतिस्वरत्वं भवति इति भावः। तर्हि नाम प्रकृते समासस्य भूतपूर्वार्थता इति न, भूतपूर्वे पूर्वशब्दः, नाम पूर्वशब्दः यदा भूतपूर्वत्वं भजते इति अर्थः क्रियमाणः अस्ति। आढ्यो भूतपूर्व इति, यः पूर्वमाढ्यः आसीत् स एव मुच्यते इति। आढ्यः भूतपूर्वः, आढ्यश्चासौ पूर्वश्च इति प्रकृते तत्र समासः अवगन्तव्यः। नाम तत्पुरुषः तु कथञ्चित् भवेदेव, एवं खलु। मूले किमुक्तवान्, पूर्वशब्दः वृत्तिविषये भूतपूर्वे वर्तते इति अस्ति। व्याख्याता कथयति अत्र विशेषणसमासः मयूरव्यंसकादिर्वा, विशेषणसमासः अथवा मयूरव्यंसकादित्वाद्वा समासः वक्तव्यः। अग्रे कथयति आढ्यशब्दः आङ् पूर्वात् नाम स्वरव्यवस्थां कथयन्नस्ति। आढ्यशब्दः आङ् पूर्वात् ध्यायतेः, नाम ध्यै चिन्तायाम्। घञर्थे कविधानम् इति कर्मणि कः। सम्यक्। इत्यनेन कर्मणि कप्रत्ययः प्रकृते भवति। आतो लोपः इत्यनेन आकारस्य लोपः भवति। आत्तुं नाम धातोः आत्तुं भवति, ततः लोपः भवति। तर्हि आध्य इति जायते। पृषोदरादित्वात् हस्य ढः, पृषोदरादिगणे पठितत्वात् हकारस्य स्थाने ढकारः भवति। थाथादिस्वरेण अन्तोदात्तः। थाथ घञ्ताज् वितृकाणाम् इति सूत्रं वयं पठितवन्तः स्मः खलु। तेन अन्तोदात्तता प्रकृते भवति। अतः तत्र समासस्य, नाम आढ्य पूर्व इत्यस्य पदस्य समासस्य इत्यनेन सूत्रेण अन्तोदात्तता प्राप्ता वर्तते। थाथ घञ्ताज् वितृकाणाम् इति सूत्रम् अग्रे आगमिष्यति, प्रायः तावता न पठितमस्ति इति चिन्तयामि। अस्तु। तर्हि प्रकृते अन्तोदात्तता प्राप्ता, परन्तु तां प्रबाध्य पूर्वपदप्रकृतिस्वरः एव भवति इति कृत्वा आढ्य इत्यत्र यकारात् परतः अकारः यः सः उदात्तः भवति, शेषनिघातः भवति। ततः यथा यथं स्वरितात् संहितायाम् अनुदात्तानाम् इति क्षन्तव्यः, किं तद् उदात्ताद् अनुदात्तस्य स्वरितः इति, तदनन्तरं स्वरितात् संहितायाम् अनुदात्तानाम् इति च विधिः ज्ञेयः। अग्रे कथयति प्रत्युदाहरणं प्रस्तौति। ततः पूर्वं किमुक्तवान् मूले, पूर्वशब्दः वृत्तिविषये भूतपूर्वे वर्तते। वृत्तिविषये प्रकृते समासवृत्तिः वर्तते खलु। अतः वृत्तिविषये गम्यमाने पूर्वशब्दः भूतपूर्वार्थे प्रयुज्यते इति कथयति। अग्रे कथयति तत्र परमपूर्व इति मूले उक्तवान् खलु। भूतपूर्वे किं परमपूर्वः। व्याख्याता कथयति परमश्चासौ पूर्वश्च इति योऽयं वाक्यार्थः पूज्यमानतालक्षणः तस्मिन् इह प्रत्युदाहरणे समासः। परमश्चासौ भूतपूर्वश्चेति विग्रहे तु उदाहरणमेव इति। नाम प्रकृते
पूर्वशब्दः यः वर्तते सः पूर्वशब्दः भूतपूर्वार्थेन वर्तते इति कृत्वा अत्र प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरत्वं न भवति, अपि तु तत्र समासस्येति अन्तोदात्तता एव भवति इति भावः। समीचीनं। ततः अग्रे पश्यामः। अग्रिमं सूत्रम्, अस्मिन् सूत्रे तावानेव विशेषः। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। सविधः मूले पश्यामश्चेत् सविधसनीडसमर्यादसवेशसदेशेषु सामीप्ये इत्यस्ति। सम्यक्। तत्र सूत्रस्य पदच्छेदं पश्यामः। सविधसनीडसमर्यादसवेशसदेशेषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। सामीप्ये इत्यपि सप्तमी विभक्तेः एकवचनान्तं भवति। विभक्तिः सप्तमी एव, परन्तु एकवचनम्। आम्, सविधञ्च सनीडञ्च समर्यादञ्च सवेशञ्च सदेशञ्च। सविधसनीडसमर्यादसवेशसदेशानि तेषु सविधसनीडसमर्यादसवेशसदेशेषु इति सप्तमी विभक्तेः बहुवचनान्तता उक्ता एव। तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्येदितीया कृत्याः इत्यतः तत्पुरुषे इत्यनुवर्तते। किञ्च बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति चानुवर्तते। सम्यक्। मूले शेषपूरणेन सूत्रार्थः उक्तः। एषु पूर्वं सामीप्यार्थेषु सविधादिषु किमुक्तम्? एषु पूर्वं यद् वर्तते, एषु नाम एषु परेषु। केषु परेषु? तत्र सामीप्यार्थेषु विद्यमानेषु सविधादिषु उत्तरपदेषु पूर्वपदं प्रकृत्या तत्पुरुषे इति उच्यते। एवं खलु? मूले पूर्वं यदुक्तं तेन पूर्वपदं ग्राह्यं। परतः एते शब्दाः अपेक्षिताः भवन्ति। समासस्य इति व्यवस्थायाः एव बाधिका व्यवस्था एषा भवति। समीचीनम्। उदाहरणानि क्रमशः पश्यामः। तत्र मद्रसविधमिति इत्यस्ति। समीचीनं। सर्वत्रोदाहरणे षष्ठीसमासः। अस्तु, नाम मद्रस्य सविधम् इति अग्रे गान्धारस्य सनीडं कश्मीरस्य समर्यादं मद्रस्य सवेशं मद्रस्य सदेशम् इति कथयति व्याख्याता। एवं खलु? क्रमशः गच्छामः। सः अग्रे समर्यादमित्यत्रापि किञ्चित् कथयन् अस्ति। पश्यामः। मद्रः रगन्तेन आद्युदात्तः। अस्तु, मद्रशब्दः अत्र आगतः खलु। मद्रसविधम् इत्यत्र मद्रशब्दः पूर्वमपि आगतः वर्तते। तत्र नाम अस्य किमुक्तं? रगन्तेन, रक् इति औणादिकः प्रत्ययः स्फायितञ्च इत्यादि सूत्रमासीत् खलु। रगन्तेन आद्युदात्तः नाम रकप्रत्ययान्तद्वारा प्रकृते आद्युदात्तता भवति। अतः मकारात् परतः विद्यमानः अकारः प्रकृतिभावत्वं नाम अकारस्य स्वरः उदात्तः प्रकृतिभावं प्राप्नोति। ततः शेषनिघातः, ततः अनुदात्तं पदमेकवर्जं, ततः क्षन्तव्यः शेषनिघातः अनुदात्तं पदमेकवर्जमिति समानः एव विषयः। ततः तत्र किमित्युच्यते नाम उदात्तादनुदात्तस्य स्वरितः, ततः स्वरितात् संहितायाम् अनुदात्तानामिति शेषनिघातः भवति। सम्यक्। गान्धारसनीडम् इत्येव वर्तते खलु उदाहरणम्।
व्याख्याता कुतः गान्धारिः इति कथयति इति द्रष्टव्यम्। पाठभेदः वा द्रष्टव्यः। वस्तुतः अत्र मूले एव पाठभेदः अस्ति। मूले क्वचित् गान्धारिसनीडम् इत्यपि दृश्यते। पाठभेदः दृष्टः मया। अतः अस्य पुरतः अयं पाठः स्यात् कस्य? अस्माकं जयकृष्णमहोदयः यः टीकाकारः अस्ति, अतः सः एवं लिखितवान् स्यात्। नागेशः तथा किमपि लिखति वा? सत्यं नागेशः अपि लिखति गान्धारिः। अतः परन्तु मूले पाठभेदाः दृश्यन्ते। मम पुरतः यः पाठः अस्ति तत्र गान्धारसनीडमिति दृश्यते। अन्यत्र एकं पाठभेदं पश्यन्नस्मि, तत्र गान्धारसनीड इति दृश्यते। परन्तु नागेशं पाठान्तरम् इतोपि पश्यामि चेत् तत्र गान्धारी इति शब्दः दृश्यते। सम्यक्। अस्तु, व्याख्याता कथयति कर्मादिनाञ्च इति आद्युदात्तो वा कः गान्धारशब्दः। ततः समासस्य इत्यनेन अन्तोदात्तता भवति, परन्तु प्रकृतसूत्रेण सविधसनीड् इत्यादिना पूर्वपदप्रकृतिस्वरः भवति। ततः शेषनिघातः, तथा उदात्तादनुदात्तस्य स्वरितः, तथा स्वरितात् संहितायामनुदात्तानां। समीचीनं। तदनन्तरं काश्मीरशब्दविषये कथयति। काश्मीरो लघावन्ते इति मध्योदात्तः। लघावन्ते द्वयोश्च बहवशो गुरुः इति पूर्वं पठितं खलु। तद्विषये इदमुच्यते। तर्हि प्रकृते मध्योदात्तता यदा भवति तदा मकारात् परतः विद्यमानः यः ईकारः वर्तते खलु, सः ईकारः उदात्ततां भजते। ततः प्रकृते समासस्येति अन्तोदात्तता प्राप्ता भवति, परन्तु प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरानन्तरम् अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानाम् इति स्वरसञ्चारः अत्र अवगन्तव्यः। व्याख्याता कथयति सविधादीनाम् इह विधया इत्येवम् आदिका व्युत्पत्तेः केवलं। नाम प्रकृते सविध इत्येतेषां शब्दानां साधनाय तत्र सः विधया, यथा सविध इति शब्दस्य विग्रहः वक्तव्यश्चेत् सः विधया, तदनन्तरं सः इत्यस्य स्थाने सादेशे सति स विधा, पुनः तत्र नाम अव्ययीभावस्था व्यवस्था यदि एषा अवगन्तव्या तर्हि सविधं सादृश्यादिकं यदि करणीयं, सादृश्यार्थं पुरस्कृत्य प्रकृते एतादृशी व्युत्पत्तिः उच्यते, तर्हि सा किमुच्यते? इत्येवमादिका व्युत्पत्तिः एव केवलं, न सा व्युत्पत्तिः उच्यते तावदेव। वस्तुतः व्युत्पत्तिगतः अर्थः अपि स्वीक्रियते इति नास्ति। कुतः कथयति? समीपवाचिनस्त्वेते समुदायाः। नाम एते समुदायाः समीपवाचिनः वर्तन्ते इति भावः। एवं खलु, मद्रादीनां सविधं समीपमित्यर्थः इत्युच्यते। एवं खलु, तर्हि सविध इति शब्दे तु भवतु नाम, परन्तु सनीड, समर्याद, सवेश, सदेश एतेषामपि सर्वेषां समानः अर्थो वा इति चेत् तथा कदाचित् न स्यात्। ईषदर्थभेदः तु स्यादेव। अस्तु, काश्मीरस्य समर्यादम् इत्यत्र किं कथयति तदपि पश्यामः। ततः पूर्वं गान्धारसनीडं, सत्यं, सर्वेषामपि समीपार्थः एव अत्र ग्राह्यः। यतः स्पष्टतया उक्तवान् खलु, नाम प्रकृते व्युत्पत्तिः केवला दर्श्यते तावदेव, तस्याः व्युत्पत्त्याः अर्थः अपि अत्र ग्राह्यः इति नास्ति। अर्थः तु एकः एव सर्वत्र, सामीप्यम् इति। समर्यादम् इति कथयति। ओपसर्जनस्य इति सहस्य सादेशः। चैत्रसमर्यादम् इति षष्ठी समासः।
चैत्रसमर्यादं चैत्रस्य समर्यादं परन्तु मूले तु काश्मीरसमर्यादम् इति खलु अस्ति। चैत्रसमर्यादमिति उदाहरणं नास्ति खलु। अतः चैत्रसमर्यादम् इति उदाहरणान्तरं दृश्यते वा इति द्रष्टव्यम्। एवं मद्राणां सवेशं नाम मद्राणां समीपमिति अर्थः। मद्राणां सदेशं नाम मद्राणां समीपमिति अर्थः। समीपार्थ एव एते शब्दाः वर्तन्ते। एवं खलु। अतः सर्वत्रापि प्रकृते पूर्वपदप्रकृतिस्वरः भवति। गान्धारसनीडम् इत्यत्र अस्माभिः विचारः कृतः खलु। तत्र किमुक्तं मध्योदात्तः। तर्हि नैव गान्धार इत्यत्र नोक्तवान् खलु। काश्मीरशब्दे कर्मादिनाञ्च इत्युदात्तः इति आद्युदात्तः इति गान्धारशब्दविषये उक्तं। काश्मीरशब्दे मध्योदात्तः इत्युक्तं। मद्रसवेशं मद्रसदेशम् आं तत्र उक्तं खलु पूर्वमेव यत् मद्रशब्दः रगन्तेन उदात्तः। रगन्तेन उदात्तः नाम रकप्रत्ययान्ततया अस्य उदात्तता भवति इति आद्युदात्तता भवति इति तच्च अस्माभिः पूर्वं दृष्टमेव। अतः सर्वत्रापि समासस्य इति अन्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरः भवति। ततः शेषनिघातः, ततः स्वरितविधानं, ततः प्रचयः अर्थात् एकश्रुतिः इति। सम्यक्। ततः अग्रे अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता सूत्रं प्रति इङ्गितं करोति। विस्पष्टा इति मूले सूत्रं वर्तते। विस्पष्टादीनि गुणवचनेषु इति। तत्र विस्पष्टादीनि इति प्रथमाविभक्तेः बहुवचनान्तं पदं भवति। ततः पूर्वं मूले मया किमपि न त्यक्तं वा? त्यक्तं तत्र नाम गतसूत्रस्य मूले दलकृत्यं त्यक्तं। सामीप्ये किं सह मर्यादया समर्यादं क्षेत्रं चैत्रसमर्यादं प्रकृते चैत्रस्य मर्यादं एतस्मिन् विषये एव व्याख्याता तत्र उक्तवान्। समर्यादमिति प्रत्युदाहरणविषये कथयन् अस्ति। न तु तत्र पूर्वं किमुक्तं काश्मीरसमर्यादम् इत्येतस्मिन् विषये न कथयति। समर्यादमिति प्रत्युदाहरणचर्चाम् आरब्धवान् व्याख्याता। क्षन्तव्यः, प्रमादात् सम्यक् न व्याख्यातं, पुनः कथयामि। उपसर्जनस्य इति सा आदेशः। मूले विग्रहः तु कृतः खलु। सह मर्यादया समर्यादं चैत्रस्य समर्यादम् इदं वर्तते। किं क्षेत्रादिकं किमपि कथयति। समर्यादमिति षष्ठीसमासः। अस्तु, समीचीनम्। अतः प्रकृते नाम सविधसनीडसमर्यादसवेशसदेशेषु सामीप्यम् अत्र नास्ति। सामीप्यार्थः प्रकृते नास्ति इति कृत्वा तेन सूत्रेण पूर्वपदप्रकृतिस्वरत्वमपि न भवति, परन्तु समासस्य इति अन्तोदात्तता एव भवति इति। ततः व्याख्याता कथयति सविधादिषु किं मद्रसमीपं। सम्यक्। अत्र सविधादयः शब्दाः सामीप्यार्थकाः ये परिगणिताः तेन सन्ति। यद्यपि अस्ति सामीप्यार्थकः एव शब्दः, परन्तु सः भिन्नः वर्तते। सम्यक्। अतः मद्रसमीपम् इत्येव तत्र मद्रसमीपम् इत्यत्र सविधादिषु विद्यमानः यः कोऽपि परतः नास्ति इति कृत्वा पूर्वपदप्रकृतिस्वरः न भवति, परन्तु समासान्तस्वर एव भवति इति भावः। समीचीनम्। ततः अग्रिमं सूत्रम् आरब्धमेव अस्माभिः। विस्पष्टादीनि वचनेषु विस्पष्टादीनि इति प्रथमाविभक्तेः बहुवचनान्तं भवति। गुणवचनेषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। समीचीनम्। तत्र विस्पष्टः आदिः येषां तानि विस्पष्टादीनि तानि कानि बहुव्रीहिः खलु। तानि कानि इति चेत् शब्दस्वरूपाणि अन्यपदार्थत्वेन अत्र ग्राह्याणि। गुणं वक्ति इति गुणवचनं तेषु गुणवचनेषु। समीचीनम्।
तत्पुरुषे तुल्यार्थतृतीया सप्तम्यपमाना द्वितीया सप्तम्यपमाना व्ययद्वितीया कृत्याः इत्यतः तत्पुरुषे इत्यनुवर्तते। सम्यक्। बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदम् इति चानुवर्तते। सम्यक् इति वर्तते। सूत्रार्थः व्याख्याता कथयति गुणवचनेषु परेषु परतः नाम उत्तरपदत्वं किं गुणवचनम् अपेक्षितं विस्पष्टादीनि पूर्वपदानि प्रकृत्या स्युः पूर्वपदानि विस्पष्टादीनि यानि वर्तन्ते तत्र विद्यमानः यः स्वरः सः प्रकृत्या भवति प्रकृतिभावं प्राप्नोति इत्यर्थः। समीचीनं। ततः तत्र उदाहरणं द्रष्टव्यम्। उदाहरणादपि पूर्वम् अत्र गणपाठः मूले एव पठिष्यते, मूलकारेण एव पठ्यमानः वर्तते। नाम कानि विस्पष्टादीनि इति भावः। विस्पष्टकटुकम् इति अस्ति। सम्यक्। तत्र कथयति व्याख्याता कथयति स्पशबाधनस्पर्शयोः इत्यस्य ण्यन्तस्य निष्ठायां वादान्तशान्त इति स्पष्टशब्दः निपातितः। सूत्रमस्ति खलु वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः। तत्र अयं शब्दः निपातितः। तस्य विशब्देन गतिसमासः विस्पष्ट इति जायते। विस्पष्टं कटुकमिति विग्रहः कस्य विस्पष्टकटुकम् इत्यस्य। एवं खलु। तर्हि मूले किं कथयति विस्पष्टशब्दो गतिरनन्तरः इत्याद्युदात्तः। गतिरनन्तरः इति सूत्रं तु अग्रे आगमिष्यति, पठिष्यते अस्माभिः। एवं खलु। तेन आद्युदात्तः तर्हि किं समासस्य इत्यनेन अन्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण अत्र पूर्वपदप्रकृतिस्वरत्वं भवति। अतः वकारात् परतः इकारः सः उदात्तः भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः इत्यनेन पकारात् परतः विद्यमानः आकारः स्वरितः भवति। ततः तत्र नाम स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः भवति, प्रचयो भवति इत्यर्थः। सम्यक्। व्याख्याता किं कथयति इति पश्यामः। तत्र मूले तु यद्यपि अग्रे दलकृत्यानि उच्यमानानि सन्ति, ततः पूर्वं व्याख्यात्र दलकृतानां तत्र नाम दलकृत्यचर्चा कृता न दृश्यते इति भाति। तर्हि मूले एकवारं दृष्ट्वा गच्छामः कः विषयः अस्ति। विस्पष्टेति किं परमलवणम् एवं खलु न वा। प्रकृते सूत्रे विस्पष्टादीनिति कुतः उक्तं नाम विस्पष्टादिगणे पठिताः ते शब्दाः भवेयुः, अन्यथा एषा उक्ता व्यवस्था न भवति इति। तर्हि तत्र उच्यते परमलवणम् इति। नाम परमिति शब्दः विस्पष्टादिगणे तु नास्ति इति कृत्वा प्रकृते पूर्वपदप्रकृतिस्वरत्वं न भवति, अपि तु समासस्वरान्तता एव। समासस्य इत्यनेन अन्तःस्वरः एव भवति, अन्तोदात्तता एव भवति इति भावः। गुणेति किं गुणवचनेषु इत्युक्तं खलु। विस्पष्टब्राह्मणः प्रकृते विस्पष्टशब्दः पूर्वपदत्वेन अस्ति, परन्तु परतः ब्राह्मणशब्दः गुणवाचकः नास्ति इति कृत्वा प्रकृतेपि पूर्वपदप्रकृतिस्वरत्वं न भवति, अपि तु समासस्य इति अन्तोदात्तत्वमेव भवति इति भावः। सम्यक्। विस्पष्टविचित्र इत्यत्र कथयिष्यति व्याख्याता। कश्चन विचारः तेन दीर्घः क्रियमाणः वर्तते। आदौ वयं व्याख्यातारं क्रमशः पश्यामः। किं कथयति विस्पष्टकटुकमिति इत्यत्र निपातितः इति एतावत्पर्यन्तं व्याख्याता पठिता खलु। ततः परं पश्यन्तु तस्य विशब्देन गतिसमासः
एतदपि पठितं विस्पष्टं कटुकमिति विग्रहः इत्यपि पठितम्। अग्रे पश्यन्तु विस्पष्टादीनि शब्दप्रवृत्तिनिमित्तस्य विशेषणानि न तु द्रव्यस्य कटुकादिशब्दैः गुणवद्द्रव्यम् अभिधीयते इति सामानाधिकरण्याभावात् कर्मधारयाभावे सुप्सुपेति समासः नाम सुप्सपा इति एव समासः तत्र वक्तव्यः। विचित्रेत्यादि तत्र विस्पष्टविचित्रव्यक्त इत्यादयः शब्दाः सन्ति खलु गणयत्र विस्पष्टविचित्रव्यक्तसम्पन्नपण्डितकुशलचपलनिपुण। सम्यक् व्याख्याता कथयति चित्रीकरणे चुरादिणन्तादेः अच् विशेषणेन चित्रं विचित्रं प्रासमासः एवं खलु तत्पुरुषे तुल्यार्थ इति अव्ययपूर्वपदप्रवृत्तिसूत्रेण उदात्तः कः विचित्रशब्दः। चितिसंज्ञाने निष्ठा विगतं चित्रम् अस्य इति विचित्रः बहुव्रीहौ प्रवृत्त्या पूर्वकमिति आद्युदात्तः। सम्यक् अञ्जुव्यक्तौ इति व्यक्तशब्दं कथयन्नस्ति। नाम विचित्रशब्दस्य स्वरः परिचायितः व्याख्यात्र अतः तस्यापि गुणवाचके शब्दे परतः भवन्तः समासं कुर्वन्ति तर्हि विचित्रशब्दस्य आद्युदात्तताम् अवगच्छन्तु इति भावः। आद्युदात्तता च विचित्रशब्दस्य प्रतिपादिता व्याख्याता। इदानीं व्यक्तशब्दविषये कथयति विस्पष्टशब्दविषये तु चर्चा उदाहरणे एव कृता खलु विचित्रशब्दविषये उक्तवान्। इदानीं व्यक्तशब्दविषये कथयति तत्र मूलतः धातुः भवति तत् कथयति व्याख्याता अञ्जु व्यक्त्यादिषु सम्यक् तस्य विपूर्वस्य निष्ठायां गतिस्वरे उदात्तस्वरितयोः इति स्वरितादिः पदे कर्तरिक्तः। स्वरितादि नाम किमुक्तवान् एतावता व्यक्तशब्दः स्वरितादित्वं भजते स्वरिताद्यत्वं भजते इति भावः। इदानीं नाम व्यक्तशब्दः स्वरितादित्वं भजते यदि तर्हि तत्र यदि केनचन गुणवाचनेन भवन्तः समासं कुर्वन्ति तर्हि एतं स्वरितमादाय पूर्वपदप्रकृतिस्वर विचारं कुर्वन्तु इति भावः। ततः स्वरसञ्चारविचारमपि कुर्वन्तु इति भावः। सम्पन्नशब्दविषये कथयति अधुना व्याख्याता पदेः कर्तरि क्तः थाथादिस्वरेण थाथा घञ्तादिवितरकाणाम् इति सूत्रं खलु पठिष्यते अग्रे इति सूत्रेण अन्तोदात्तः एवं खलु। तर्हि अन्तोदात्तता यदा लब्धा ततः परं वयं स्वरसञ्चारविधानं कर्तुं शक्नुमः समासस्य इति अन्तोदात्ततां प्रबाध्य। व्याख्याता कथयति गतिस्वरस्तु न कर्मणीति तत्र वर्तते अयं कर्तरिक्तः सम्यक् इति सम्पन्नशब्दविषये उक्तवान्। इदानीं पटुशब्दः मूले क्व आगतः सम्पन्न इति अस्ति पण्डितकुशलचपलनिपुण पटुशब्दमादाय विचारं कुर्वन् अस्ति। अस्तु पश्यामः फलपाटिनमिमनिजनां कुक्पटिनाकिधतश्च इति उप्रत्ययान्तः पटुशब्दः पटशब्दात् कुप्रत्ययः सति अयं शब्दः सिद्ध्यति इति भावः कुक्प्रत्ययः तत्र निदिति अधिकारात् आद्युदात्तः कः पटुशब्दः। तर्हि व्याख्यातुः दृष्ट्या मूले पटुशब्दोऽपि अस्ति परन्तु मूले पटुशब्दः मम पाठे न दृश्यते अन्यत्रापि दृष्टं चेत् तत्रापि न दृश्यते पाठान्तरेषु कदाचित् द्रष्टव्यं मृग्यं। ततः पण्डितशब्दविषये कथयति श्रुतपूर्वः अयं तु शब्दः एवं खलु सर्वे शब्दाः श्रुतपूर्वः कथं स्वरव्यवस्था इति भावः। यथा पटुशब्दविषये उक्तवान् आद्युदात्तः तदा केनचन गुणवाचनेन यदि समासः कर्तव्यः तर्हि एतमाद्युदात्तं पुरस्कृत्य समासस्य इति अन्तोदात्ततायाः बाधं कृत्वा ततः स्वरसञ्चारविधानं कर्तव्यं। स्वरसञ्चारो नाम तदेव आदौ अस्य पूर्वपदप्रकृतिस्वरत्वं ततः अनुदात्तं पदमेकवर्जं ततः तत्र उदात्तात् अनुदात्तस्य स्वरितः ततः स्वरितात् संहितायाम् अनुदात्तानाम् इति भावः। ततः पण्डितशब्दविषये कथयति पडिगतौ तः प्रत्ययस्वरः सम्यक् औणादिकत्वात् क्षन्तव्यः तत्र इदित्वा नुं भवति इडागमश्च अतः
व्याख्यातः उणादिवृत्तौ तु पणव्यवहारे स्तुतौ च ञमन्ताड्डः एवं खलु नाम पण्डाशब्दः साधितः एतावता एषः तर्हि प्रकृते किं कथयति पडिगतौ क्तप्रत्ययः क्तः प्रत्ययस्वरः नाम क्तः इति प्रत्ययस्वरः भवति तर्हि एतावता पण्डित नाम क्तप्रत्यये सति पण्डित इति शब्दः एवमपि साध्यते अणादिवृत्तौ तु पणव्यवहारस्तुतौ इत्यनेन नाम यमन्ताड्डप्रत्ययः उच्यते एवं खलु ङ इति यं प्रत्याहारे अन्तर्भवति खलु डप्रत्ययः एषा व्यवस्था पूर्वं पठिता अस्ति ततः अदन्तलक्षणः टाप् भवति पण्डा इति सिद्ध्यति ततः अग्रे विग्रहः उच्यते ततः व्याख्यात्र उच्यते पण्डा बुद्धिः सा सञ्जाता अस्य इति तारकादित्वात् इति च तदस्य सञ्जातम् इति तारकादिभ्य इतचित् प्रत्ययः भवति खलु पूर्वं पठितः अस्ति एषोऽपि प्रत्ययः नाम एषा व्यवस्था अपि पूर्वं पठिता अस्ति एवं खलु तारकादित्वात् इतच् इति अस्ति खलु एवमुक्तं उणादिवृत्तौ एवमुक्तं तारकादित्वात् इतचित्तेनन्तरं पूर्णविरामः मम पुस्तके दृश्यते सः अपसारणीयः नाम एवमुक्तम् एवं क्व उक्तम् उणादिवृत्तौ उक्तम् इति भावः सम्यक् एवं चेत् तर्हि तु अत्र स्वरव्यवस्था द्रष्टव्या डप् प्रत्ययः भवति खलु प्रत्ययस्वरमादाय एव प्रकृते व्यवस्था द्रष्टव्या यतः क्तप्रत्ययमादाय दृष्टा इति चिन्तनीयं पण्डित सम्यक् इति शब्दे तर्हि तदेव अत्रापि पूर्वपदप्रकृतिस्वरविवेकस्य करणाय एवं व्युत्पत्तिः व्याख्यात्रात्र उच्यमाना अस्ति इति भावः ततः कुशान् लाति इति कुशलः कुशलशब्दः अस्ति मूले खलु कथयति आदोनुपसर्गे कः नाम कुश इति अनुपसर्गे पूर्वपदे ला धातोः कप्रत्ययः भवति कथयति इति कृतस्वरेण अन्तोदात्तः नाम अयम् अन्तोदात्ततां भजते अतः एताम् अन्तोदात्ततां मनसि कृत्य अन्या स्वरसञ्चारव्यवस्था अवगन्तव्या यदि भवन्तः परतः गुणवचनेन शब्देन सह अस्य समासं कुर्वन्ति तत्र समासे सम्यक् च्यपलशब्दविषये कथयति चुपवन्दायां गतौ अस्मात् चुपेरच्चोपधायाः इति कलप्रत्ययः पूर्वं पठितमस्ति तत्र वृषादिभ्यश्चित् इत्यतश्चिदिति वर्तमानात् अन्तोदात्तः केन चितः इत्यनेन अतः अन्तोदात्तत्वं मनसि कृत्य प्रकृते गुणवाचके शब्दे परतः समासे स्वरसञ्चारव्यवस्था अवगन्तव्या सम्यक् पूर्णकर्मणि शुभे निपुणशब्दविषये कथयति तत्र धातुः पूर्णकर्मणि शुभे युगपधज्ञाप्रीगिरः कः एवं खलु थथात् इति जातमस्ति थाथाद् इति वक्तव्यं थाथादिस्वरेण अन्तोदात्तः थाथ घञ्ताज् अतः अस्यापि गुणवचने शब्दे परतः समासे तत्र स्वरसञ्चारम् अवगच्छन्तु इत्यर्थं सर्वेपि शब्दाः अत्र विस्पष्टादिगणे पठिताः वर्तन्ते तेषां व्युत्पत्तिं दर्शितवान् व्याख्यातुः तत्र क्षन्तव्यः पठितॄणां स्वरपरिचयः यथा सुकरः स्यात् सरलः स्यात् तदर्थं व्याख्याता एतं विवरणम् एतावन्तमत्र उक्तवान् समीचीनम् एतावान् विशेषः अस्मिन् सूत्रे भवति अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति षज्ज्या मूले सूत्रं पश्यामश्चेत् सूत्रं भवति षज्ज्या वमकन्पापवत्सुभावे कर्मधारये इति सूत्रस्य पदच्छेदं पश्यामः षज्ज्या वमकन्पापवत्सु इति तत्र सप्तमी विभक्तेः बहुवचनान्तं पदं भवति भावे इत्यपि सप्तमी विभक्त्यन्तं भवति परन्तु एकवचनमत्र भवति कर्मधारये इत्यपि सप्तमी विभक्तेः एकवचनान्तं पदं भवति समीचीनम् इदानीं प्रकृते पश्यन्तु कर्मधारयः विशेषेण परिगणितः नाम कर्मधारयः एव अपेक्षितः अतः प्रकृते तदेव
नाम तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्येदित्या कृत्याः इत्यतः तत्पुरुषे इत्यस्य सम्बन्धः अपेक्षितः इति नास्ति। यतः कर्मधारयः साक्षात् परिगणितः, कर्मधारय इति साक्षात् परिगणनेन तु तत्र अन्यविधाः तत्पुरुषाः वारिताः भवन्ति इत्यपि अत्र बुद्धौ स्थापयेम। तत्र व्याख्याता कथयति षज्यकानाम् आदेशानां षज्यकानाम् इति वक्तव्यं वा इति उत्तरपदत्वसम्भवात् उत्तरपदत्व असम्भवात् सामर्थ्यात् तद्वद् उत्तरपदं गृह्यते इत्यादेशवतीति मूले कोक्तम् अस्तु। मूले पश्यन्तु। श्र्याज्यकन् इति आदेशवति अवमशब्दे, अवम इति शब्दः परतः यदा भवति, पापवाचिनि च उत्तरपदे भाववाची पूर्वपदं प्रकृत्या स्यात् इति शेषः द्रष्टव्यः। तत्र मूले पश्यन्तु, त्रयः आदेशाः वर्तन्ते। श इति आदेशः, प्रशस्यस्य शः, जश्च इति आदेशः पठितः खलु पूर्वं। श्यज्यकनां सम्यक् तत्र श्यज्यकानाम् इति नास्ति, अहमेव भ्रान्तः आसं, परन्तु सम्यक् पठित्वा अधुना ज्ञातं। श्यज्यकनाम् आदेशानां, नाम त्रयः आदेशाः वर्तन्ते। उत्तरपदत्व असम्भवात्, उत्तरपदत्वम् एतेषां न भवन्ति, यतः एकः एव आदेशः भवति। कथयति सामर्थ्यात् तद्वद् उत्तरपदं गृह्यते, नाम इति आदेशत्रयेण युक्तं यद् उत्तरपदं वर्तते इत्यादेशवती इति। पुनः सूत्रार्थम् अवधानेन पश्यामः। षज्यकन् इत्यादेशवती इत्यादेशवती अवमशब्दे पापवाचिनि च उत्तरपदे, सम्यक्, नाम श्यज्यकन् इति एते भवन्ति यस्मिन् पदेषु तादृशेषु कश्चन परतः भवति यदि, तदा अवमशब्दः यदा परतः भवति तदा पापवाचकं यत्किमपि पदम् अथवा कश्चन शब्दः परतः भवति तदा तादृशे उत्तरपदे भाववाची पूर्वपदं प्रकृत्या, नाम पूर्वपदं यद् भाववाचकं वर्तते तत् प्रकृत्या, नाम तत्र पूर्वपदप्रकृतिस्वरः भवति। क्व कर्मधारये, कर्मधारयसमासे इत्यपि न विस्मर्तव्यं। सम्यक् व्याख्याता कथयति इष्ठेयसुनोः, नाम इष्ठन् इयसुन् इत्यनयोः द्वयोः स्थाने प्रशस्यस्य शः ज्यच, नाम इति, नाम प्रशस्यस्य शः इत्यनेन श इति आदेशः भवति। इष्ठेयसुनोः, नाम इष्ठन् अपि च इयसुन् इति प्रत्यये परतः इति भावः, न तु तयोः स्थाने। प्रशस्यस्य शः, नाम प्रशस्यस्य स्थाने श इति आदेशः पूर्वं पठितः, ज्य च इत्यनेन ज इति आदेशः भवति पूर्वं पठितः। युवाल्पयोः कनन्यतरस्याम्, सम्यक् अयमपि आदेशः वर्तते, नाम युवाल्पशब्दयोः कन् इति एवं रीत्या एषः आदेशः भवति अन्यतरस्याम् अजाद्योः परतः। इदमपि पूर्वं पठितं वर्तते, क्रमशः ज्ञास्यते। सम्यक्, तर्हि षादेशसम्बद्धम् उदाहरणं पश्यामः। मूले अस्ति गमनश्रेष्ठं। सम्यक्, कर्मधारयः एव अत्र भवति, अतः गमनं चैतत् श्रेष्ठं च इति अत्र अवगन्तव्यं। गमनशब्दः ल्युडन्तः वर्तते, लिति इत्यनेन अन्तोदात्तता भवेत् खलु। लिति प्रत्ययात् पूर्वम् उदात्तं भवति, तर्हि आद्युदात्तता सम्पद्यते, नाम गम् इत्यस्मात् खलु लिति प्रत्ययः ल्युट् विहितः, तस्य अनादेशः क्रियते, अतः आद्युदात्तता भवति। अतः गकारात् परतः अकारः यः सः उदात्तः भवति, शेषनिघातः। उदात्तादनुदात्तस्य स्वरितः ततः प्रचयः, अर्थात् एकश्रुतिः भवति। सम्यक्, श इदं ज्य इत्येतस्य उदाहरणमुच्यते। गमनज्यायः इत्यस्ति खलु। अत्र गमनज्यायस् इत्यनयोः कर्मधारे समासः भवति। गमनं चैतज्यायः च, अत्रापि समासस्य इति अन्तोदात्तता भवति। अपि च प्रकृते
ज्य इति आदेशोऽपि वर्तते, उक्तं खलु। ज्य च प्रशस्य इत्यस्य एव स्थाने भवति खलु सः आदेशः इति स्मरन्नस्मि। अतः नैव ईयसुनि परतः खलु, तथा नास्ति। अजाद्योः प्रत्ययोः तत्र उक्तं खलु प्रशस्यस्य ज्यादेशः स्याद् इष्ठे ईयसोः, अर्थात् इष्ठन् इति प्रत्ययः परतः अपेक्षितः एव खलु। अतः प्रशस्य ततः ईयसुन् ईयस्, तदनन्तरं ज्यादेशः भवति ज्यायस् इति सिद्ध्यति। ज्यादादीयसः इत्यनेन तद् आत्मव्यवस्था तत्सर्वं पूर्वं पठिता वर्तते, स्मर्तव्या, समीचीनम्। अतः प्रकृते तत्र ज्य इति आदेशयुक्तम् उत्तरपदं वर्तते इति कृत्वा गमन इत्यत्र, नाम गमनज्यायः इत्यत्र समासस्य इति अन्तोदात्तस्वरस्य बाधः भवति, पूर्वपदप्रकृतिस्वरः भवति, ततः स्वरसञ्चारः, नाम अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः स्वरितासंहितायाम् अनुदात्तानाम् इति भावः। सम्यक्। मूले क्रमशः उदाहरणं यच्छन्नस्ति। श ज्य इत्येतद्द्वयसम्बद्धम् उदाहरणद्वयम् उक्तम्। इदानीं तृतीयः शब्दः सूत्रे भवति खलु, अवमशब्दः, तत्सम्बद्धम् उदाहरणं कथयति। गमनावमम् इत्यस्ति। गमनं चैतद् अवमञ्च, अथवा कर्मधारयुक्तः विग्रहः अत्र अयमेव भवति, कर्मधारयः वक्तव्यः यदि। तर्हि प्रकृते समासान्तोदात्तता प्राप्ता, परन्तु पूर्वपदप्रकृतिस्वरमेव भवति। लिति इत्यनेन गकारात् परतः अकारः यः उदात्तः भवति सः उदात्तः तथैव भवति, ततः स्वरसञ्चारः। अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः स्वरितासंहितायाम् अनुदात्तानाम् इति भावः। समीचीनम्। अवमकन्, इदानीं कन् सम्बद्धम् उदाहरणं कथयति। गमनकनिष्ठम् इत्यस्ति। तर्हि तत्र उक्तं खलु युवाल्पयोः कनन्यतरस्याम्, एवं खलु। सूत्रार्थः स्मृतः खलु वदनेव, नाम एतयोः कनादेशः वा स्यात् इष्ठेयसोः। इष्ठनि परतः तत्र युवशब्दः वा अथवा अल्पशब्दः वा तयोः स्थाने कन् इति आदेशः भवति। कन् इष्ठन्, कन् इष्ठ कनिष्ठ इति सिद्ध्यति। अत्रापि समासस्य इति अन्तोदात्तस्वरः प्राप्तः, परन्तु लिति इत्यनेन पूर्वपदप्रकृतिस्वरः, क्षन्तव्य इत्यनेन गकारात् परतः यः अकारः वर्तते तस्य प्रकृतसूत्रेण केन षज्जावमकन्पापवत्सु भावे कर्मधारये इति, अपि च पूर्वपदम् अत्र भाववाचकं स्यात्, समीचीनम्। अतः प्रकृते गमन इत्यत्र यः ल्युड् वर्तते सः भावार्थकः, तेन भाववाचकता गमनशब्दस्य अवगम्यते इति अपि अत्र विचारणीयं। यतः पूर्वपदं भावे इत्युक्तं खलु, उत्तरपदे किं सूत्रार्थं पुनः पश्यामः। श ज कन् इत्यादेशवति अवमशब्दे पापवाचनि चोत्तरपदे भाववाची पूर्वपदं प्रकृते एवम्, अतः भाववाचकत्वमेव गमनशब्दस्य अत्र अवगन्तव्यम्। ततः गमनपापिष्ठं किमस्ति, सूत्रे अग्रिमः विषयः किमस्ति, पापवत्सु, नाम पापवाची शब्दः यदि परतः भवति तदा इत्यस्ति पापिष्ठमिति। गमनं पापिष्ठं, गमनपापिष्ठ इत्यनयोः समासः क्रमधारय समासः भवति। व्याख्याता कथयति विन्मतोर्लुकु इति व्याख्याता कथयन्नस्ति। कोऽर्थः, विनः मतुपश्च लुग् भवति अजाद्योः प्रत्ययोः परतः इति इत्यस्ति। उदाहरणे नपुंसके भावे क्तः, अस्तु तत्तु पूर्वपदविषये कथयन्नस्ति एषः। नाम पापिष्ठ इत्यत्र तत्र लुकं कथयन्नस्ति व्याख्याता। नाम अत्र पाप इति शब्दात् आदौ मतुप विधीयते, ततः इष्ठनि परतः मतुपः लुक् भवति। एषा व्यवस्था पूर्वं पठिता अस्ति अस्माभिः।
सम्यक् इति इमानि उदाहरणानि भवन्ति। इतः परं प्रत्युदाहरणविचारः तत्र आरप्स्यते। तं विचारं वयम् अग्रे करिष्यामः। भावत्वं च कथं गम्यमानम् अस्ति तदपि व्याख्याता कथयन्नस्ति। तत्सर्वमपि वयम् अग्रिमपाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिः हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च समाससुरप्रकरणस्यास्य अस्माकं क्रमे पञ्चम एष पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।